मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन, मतदाता जंक्शन हैशटैग मतदाता जंक्शन, मतदाता जंक्शन हैशटैग मतदाता जंक्शन। मतदाता संगम स्थानस्य एकेन नूतनेन अंकेन साकं भवद्भ्यः सर्वेभ्यः भारतस्य नमस्कारः। सर्वेभ्यः भारत्याः अपि नमस्कारः। भवतां सर्वेषां स्वागतं कुर्वन्ति एकः आवश्यकः परामर्शः अस्ति यत् एकां सञ्चिकां लेखनीं चाधृत्य उपविशन्तु, अथ यत्किमपि वयं कथयामः श्रावयामश्च तस्य महत्त्वपूर्णं तथ्यं सञ्चिकायां लिखन्तु। भो भ्रातरः, अधुना किं निर्दिशन्ति? यदर्थं सञ्चिका लेखनी चावश्यकी। अस्माकं बुद्धिमन्तः श्रोतारः स्वकीये मानसे सर्वं श्रुतं वृत्तं स्थापयन्ति। भोः, किमपि न चुनावी चाचा, पूर्वं तु भवते नमस्कारः। ममापि नमस्ते चुनावी चाचा। वयं तु केवलं स्वकीयं गौरवशाली लोकतन्त्रं यैः संवर्धितं तेषां कथाः स्वकीयेभ्यः श्रोतृभ्यः सहभाजयितुम् अचिन्तयाम। इदानीं भवान् आगतवान् अस्ति, अतः शुभकार्यमिदं भवते समर्पयामः। अहो, एतत् किं वृत्तं? मयि आगते समर्पितं कार्यं कदाचित् मामपि श्रोतृरूपेण स्वीकरोतु। कथमेवं? भवतः कार्यं तु अस्याः कथायाः प्रमुखं पात्रं यत् अस्माकं मतदानकेन्द्रस्तरीय अधिकारी BLO इति अस्ति तद्वत् महत्त्वपूर्णं विद्यते। अहो, एतत् BLO वृत्तं कुतः आगतम्? आगतं न चुनावी चाचा, आनीतवान् अस्ति, यतः अद्य कथायां वार्ता भविष्यति BLO इत्यस्मिन् विषये, यो हि अस्माकं निर्वाचनप्रक्रियायाः महत्त्वपूर्णस्तम्भः विद्यते। अस्तु, तर्हि एतत् वृत्तं वर्तते। आम् चुनावी चाचा। भवतु तावत् पूर्वम् अनेन प्रेरणापरकगीतेन कार्यक्रमः प्रारभ्यते। आओ चले आगे बढ़े, लोकतंत्र गढ़े, सोन की धार चले, गंगा के पार चले, खुशियों के रंग खिले, साहस अपार मिले, कण कण में दिव्य ज्ञान, चलो करें मतदान, मतदान, चलो करें मतदान, आओ करें मतदान। अस्तु, तर्हि कथावाचनं क्रियताम्। वार्ता तु BLO विषये निर्धारिता अस्ति। अवश्यं चाचाजी। विषयस्तु पूर्वमेव कथितः, बूथ लेवल ऑफिसर। पूर्वम् एतत् ज्ञातव्यं यत् को भवति BLO, किं च कार्यं तस्य? अस्तु भारत, बूथ लेवल ऑफिसर मतदान केन्द्रस्तरीय अधिकारी, संक्षिप्तरूपेण BLO कथ्यते। अयम् अस्माकं निर्वाचनप्रक्रियायाः एको महत्त्वपूर्ण अंशो भवति यत् मतदातॄणां निर्वाचनसमस्यानां दूरीकर्तुं सहयोगं करोति, सम्यक् परामर्शं ददाति, अपि च एतत् सुनिश्चितं करोति यत् कमपि मतदातॄन् मतदाने कापि बाधा न भवेत्। किं भारती? सत्यमुक्तं चुनावी चाचा। BLO इत्यस्य महत्त्वं वयम् अनेन वृत्तेन जानीमः यत् देशस्य मुख्य निर्वाचनायुक्तः श्रीमान् राजीव कुमार महोदयः एकस्मिन् उद्बोधने तं लोकतन्त्रस्य धुरीम् अकथयत्। जानाति वा किमुक्तं तेन? अस्तु, तावत् तं शृणुमः। श्रीमान राजीव कुमार महोदयस्य कथनम्। आप साकार हैं, आप व्यवहार हैं और आप कमीशन की दृष्टि और स्वर भी हैं। डेमोक्रेसी जो लोकतंत्र का आधार है, उसमें निर्वाचन आयोग के स्वरूप के रूप में आप साकार हैं। आपके साथ किस तरीके से हम एक तरीके से पूरी कंट्री में अपनी बात पहुंचा पाते हैं और आप उसी तरीके से वोटर पूरे देश में बनाते हैं। जो आप नॉर्थ में करते हैं वही साउथ में होता है, वही ईस्ट में होता है, वही वेस्ट में होता है। भाषा कैसी भी फर्क हो, व्यवस्थाएं कोई सी भी फर्क हो, लेकिन आपके काम में कोई फर्क नहीं होता। जब भी एक सिटीजन 18 साल का होता है तो सबसे पहला किसी भी सरकारी तंत्र में पाला उसके घर जाके आपका पड़ता है, तो वो एक धारणा अपने मन में बनाता है कि सरकारी तंत्र कैसा है। आप साकार हैं, आप व्यवहार हैं, आप दृष्टि और साकार हैं, इसलिए आप सबको अत्यंत आभार है। अहो,
मुख्यनिर्वाचनायुक्तेन राजीवकुमारमहोदयेन कीदृशं वृत्तम् उक्तं, विशेषरूपेण सा लघ्वी कविता या पूर्णपरिचयं प्रस्तौति BLO इत्यस्य। आम्, सरलशब्देषु एवं कथयितुं शक्यते यत् मतदाता मनसि यावन्तः प्रश्नाः भवन्ति तेषां प्रश्नानां सम्यक् उत्तरमस्ति बूथ लेवल ऑफिसर अर्थात् मतदानकेन्द्रस्तरीय अधिकारी। कथं सः तेषां प्रश्नानाम् उत्तरं ददाति, कथं सः तेषां साहाय्यं करोति। आम भारत BLO मतदाता सूचौ नामाङ्कनम् अर्थात् एपिक कार्ड प्राप्ति हेतु च पात्राणां नागरिकाणां साहाय्यं करोति। भारत निर्वाचनायोगस्य विविध अनुप्रयोग कार्यक्रम निर्वाचन संशोधनं नूतन वृत्त प्रभृतानां च विषये नागरिकेभ्यः सूचनां प्रददाति। अपि च BLO निर्वाचक नामावल्यां नाम स्थापनाय, निस्सारणाय, शुद्धीकरणाय च विविध प्रकारकम् आवेदनपत्रम् उपलब्धयति। जानासि स्थलीय सत्यापनं करोति, तस्य च प्रतिवेदनं निर्वाचनाधिकारिणे प्रददाति। भारत तस्य च प्रतिवेदनं निर्वाचनाधिकारिणे प्रददाति। अनन्तरं BLO स्थानीयजनैः साकं सूचनायाः आदानप्रदानं करोति। भारती विधेः उचितप्रक्रियायाः अनुपालनानन्तरं निर्वाचकनामावलीतः निस्सारितस्य, मृतस्य, स्थानान्तरितस्य मिथ्यामतदातुश्च अभिज्ञानं करोति। अहो, सम्यक् वदति चुनावी चाचा। अर्थात् BLO वस्तुतः धुरी वर्तते सम्पूर्ण मतदान प्रक्रियायाः। इतोपि किञ्चित् कथ्यतां चुनावी चाचा। आम् भारती, BLO मतदानदिनात् 5 दिनपूर्वं प्रतिगृहं मतदाता सूचना चिटिकया साकं स्थानीयभाषायाम् अनुदित मतदाता निर्देशिकायाः वितरण व्यवस्थामपि करोति। मतदातृभ्योऽपि काचित् निर्देशपुस्तिका भवति किम्? आम् भारत, नूनमेव भवति। मतदातृ निर्देशपुस्तिकायां मतदानकेन्द्रे अनुपालनीयाः नियमाः भवन्ति। एवं तत्र सुरक्षा अनुदेशश्च, मतदानाय अपेक्षितम् अनुमोदितं परिचयपत्रम्, EVM, VVPAT इत्यस्य उपयोगेन मतदाननिर्देशः वरिष्ठनागरिकेभ्यः, निःशक्तजनेभ्यः, दिव्याङ्गजनेभ्यः सौविध्याय सूचनाः प्रदीयन्ते। वाह, सम्यक्। अस्तु चुनावी चाचा, मतदानात् पूर्वं यदि एतावत् कार्यं विद्यते तर्हि मतदानदिवसे तु इतोपि कार्यं वर्धते। आम् भारती, कथं न, स्वयमेव विचारयतु। BLO इत्यस्य कार्यस्य महत्त्वम्। BLO महोदयः मतदानदिवसे मतदानकेन्द्रे सहायताकेन्द्रमपि सञ्चालयति। अपि च 80 वर्षेभ्यः अधिक आयुषः वरिष्ठनागरिकेभ्यः, दिव्याङ्गजनेभ्यः, महामारीग्रसितेभ्यः मतदातृभ्यः गृहात् मतदान कर्तुं व्यवस्थामपि करोति। एतदर्थं 12D आवेदनपत्रस्य विकल्पम् उपलभ्यते। अर्थात् एकाकी BLO बहूनि च कार्याणि उत्तरदायित्वमपि किं कुर्यात्, काठिन्यमपि भविता एव। नूनमेव भारत, काठिन्यमपि आगच्छति एव। अपि च अस्मै कार्याय बहु सावधानतया समर्पणं च भवेत्। कथं तात? निर्वाचनायोगेन एतस्याः समाधानमपि अन्वेषितम्। समाधानम्? आम्, एवंविधः अनुप्रयोगः यः BLO महोदयं तत्कार्यनिष्पादने पूर्णसहयोगं करोति, तस्य नाम अस्ति गरुड एप् भारती। अहो, आम्, मयापि श्रुतमस्ति भारत। अस्तु, किमपि कथयतु अस्मिन् एप् विषये। आम्, कथयामि। नाहं नवा भवति, अपि तु कल्पना कथयिष्यति गरुड एप् विषये। सा सर्वं जानाति विषयेऽस्मिन्। परं कल्पनायाः आगमने तु विलम्बः भविष्यति। किम् एतत् कार्यं दूरभाषेण नैव कर्तुं शक्यते? अरे चुनावी चाचा, आम्, अवश्यमेव कर्तुं शक्यते। तदा तु अहं शीघ्रं कल्पनां दूरभाषां करोमि। एतस्य आवश्यकता नास्ति, कल्पना उपस्थिता अस्ति। सर्वेभ्यो नमस्कारः। अरे कल्पना, तव आगमनं सम्यक् काले भवति। अहं कल्पने, वयम् अधुना गरुड एप् विषये जानामि, सर्वं जानामि भारती। एतत् पश्य, यद्यपि अहमत्र न भवामि, परम् अनेन कार्यक्रमेण संलग्नो भवामि। एतत् पश्य, कर्णदूरभाषयन्त्रम्। अहं स्वीये दूरभाषयन्त्रे कार्यक्रमम् इमं शृण्वन्ति आगच्छामि स्म। भवतां सर्वेषामेव वार्तां शृणोमि स्म।
तदा तु भवत्याः एतदपि श्रुतं स्यात् यत् वयं गरुड ऐप् विषये वार्तां कुर्वन्तः आसम्। इदानीं भवती अपि विषये अस्मिन् किमपि प्रकाशयतु। गरुड ऐप् विषये अहं संक्षिप्तरूपेण एतदेव कथयितुं शक्नोमि यत् इदम् ऐप् BLO महोदयं निर्वाचकसम्बन्धित आवेदनपत्राणि संख्या 678 परिवर्तनानि तत्परतापूर्वकं प्रविष्टिसौविध्यं प्रददाति। सत्यापनकाले अनेन साहाय्यं प्राप्नोति। अत्र प्रलेखः, अभिज्ञानपत्र, आवेदनपत्र, चित्रं च डिजिटल रूपेण कमपि बाधां विना योजयितुं शक्यते। गरुड ऐप् इत्यस्य सर्वाधिकं वैशिष्ट्यं विद्यते निर्वाचन सम्बन्धिताः सर्वाः सुविधाः अन्तर्जालमुपरि आनयन्ति। तदर्थं गमनागमनस्य आवश्यकता न भवति। कल्पने, गरुड ऐप् विषये अहमपि वृत्तमेकं कथयामि। कथयतु कथयतु। एतत् निर्वाचनायोगस्य सूचना प्रौद्योगिकी विशेषज्ञदलेन विकसितम् 1920 अगस्त मासस्य 9 दिने यदा सम्पूर्णे भारते एतस्य आरम्भो जातः तदा समग्रेण विश्वेन दृष्टं यत् निर्वाचनायोगः नवीन प्रौद्योगिकी प्रयोगेण भारतस्य लोकतन्त्रं संवर्धयति। आम चुनावी चाचा, एतत् ऐप् अस्माकं BLO महोदयेभ्यः दिव्यास्त्रमिव विद्यते यत् तेषां कार्याणि सरल सुगम रीत्या च भवन्ति। लोकतंत्र के भाग्य विधाता मतदाता, कर्तव्य निभाना हमको अपना है आता। अपने अधिकार की शक्ति का एहसास हमें, अपने अधिकार की शक्ति का एहसास हमें, इस जिम्मेदारी से अपना गहरा नाता। मतदाता भाग्य विधाता, मतदाता मतदाता भाग्य विधाता, मतदाता मतदाता। इदानीं समयः अस्ति कार्यक्रमस्य अस्य प्रश्नोत्तरभागस्य। विगतकार्यक्रमस्य विजेतुः पुरस्करणाय, अस्याङ्कस्य प्रश्नस्य उद्घोषणाय च। आम् भोः, प्रश्नः आसीत् मतदात्री जागरूकता मञ्चतः कीदृशानां मतदातॄणां जागरणं करोति। अपि च एतस्य सम्यक् उत्तरमस्ति श्रमिकानां कर्मकराणाम्। अस्मिन् पर्याये प्रश्नस्य समुचितरमुत्तरं प्रदाय विजेत्री विद्यते न्यू विजयनगर गाजियाबाद से मनोहर लाल गांधी। मिट् अस्य अङ्कस्य प्रश्नः अस्ति, गरुड अनुप्रयोगः कस्य कार्यं सुगमं कर्तुं भारतनिर्वाचनायोगेन विकसितः अस्ति। प्रश्नं पुनः वदामि, गरुड अनुप्रयोगः कस्य कार्यं सुगमं कर्तुं भारतनिर्वाचनायोगेन विकसितः अस्ति। प्रश्नस्य उत्तरं भवन्तः अस्मान् प्रेषयन्तु। तदर्थं वाट्सएप संख्या अस्ति 9999031950। अधुना गमनवेला समागता अस्ति। श्रोतृभ्यः बहुशः धन्यवादाः। अग्रिमे अङ्के पुनः एकेन नूतनेन विषयेन साकं भवद्भ्यः मेलनं भविष्यति। भवेत् तावत् शुभम्। मतदाता जुड़ते जाए, बने तब ऐसा नया कनेक्शन। मतदाता जंक्शन, हैशटैग मतदाता जंक्शन, मतदाता जंक्शन, हैशटैग मतदाता